कदञ्चितमुदञ्चितनिकुञ्चितपदं झलझलं चलितमञ्जुकटकम् पतञ्जलिधृगञ्जनमनञ्जनमचञ्चलपदं जननभञ्जनकरम् कदम्बरुचिमम्बरवसं परममम्बुदकदम्बकविडम्बकगलम् चिदम्बुधिमणिं बुधहृदम्बुजरविं परचिदम्बरनटं हृदि भज हरं त्रिपुरभञ्जनमनन्तकृतकङ्कणमखण्डदयमन्तरहितं विरिञ्चि सुरसंहति पुरन्धर विचिन्तितपदं तरुणचन्द्रमकुटम् परं पदविखण्डितयमम्भसितमण्डिततनुं मदनमञ्जनपरम् चिरन्तनममुं प्रणवसञ्चितनिधिं परचिदम्बरनटं हृदि भज अवन्तमखिलं जगदभङ्गगुणतुङ्गममतं धृतविधुं सुरसरेत् तरङ्गनिकुरुम्भधृतिलम्बटजटं शमनदम्भसुहरं भवहरं शिवं दशदिगन्तरविजृम्भितकरं करलसन्मृगशिशुं पशुपतिं हरं शशिधनञ्जयपतङ्गनयनं परचिदम्बरनटं हृदि भज अनन्तनवरत्नविलसत्कटककिङ्किणिझलं झलझलं झलरवम् मुकुन्दविधिहस्तगतमद्दललयध्वनिधिमिद्धिमितनर्तनपदम् शकुन्तरथबर्हिरथनन्दिमुखशृङ्गिरिटिभृङ्गिगणसङ्घनिकटम् सनन्दसनकप्रमुखवन्दितपदं परचिदम्बरनटं हृदि भज अनन्तमहसंत्रिदशवन्द्यचरणं मुनिहृदन्तरवसन्तममलम् कबन्धवियदिन्द्ववनिगन्धवहवह्निमुखबन्धुरविमञ्जुवपुषम् अनन्तविभवं त्रिजगदन्तरमणिं त्रिनयनं त्रिपुरखण्डनपरम् सनन्दमुनिवन्दितपदं सकरुणं परचिदम्बरनटं हृदि भज अचिन्त्यमलिबृन्दरुचिबन्धुरगलं कुरितकुन्दनिकुरुम्बधवलम् मुकुन्दसुरबृन्दबलहन्त्रकृतवन्दनलसन्तमहिकुण्डलधरम् अकम्पमनुकम्पितरतिं सुजनमङ्गलनिधिं गजहरं पशुपतिं धनञ्जयनुतं प्रणतरञ्जनपरं परचिदम्बरनटं हृदि भज परं सुरवरं पुरहरं पशुपतिं जनितदन्तिमुखषण्मुखममुं मृडङ्कनकपिङ्गलजटं सनकपङ्कजरविं सुमनसं हिमरुचिम् असङ्घमनसञ्जलधिजन्मगरलं कबलयन्तमतुलं गुणनिधिम् सनन्दवरदं शमितमिन्दुवदनं परचिदम्बरनटं हृदि भज अजं क्षितिरथं भुजगपुङ्गवगुणं कनकशृङ्गिधनुषं करलसात् कुरङ्गप्रतुटं कपरशुं रुचिरकुङ्कुमरुचिं डमरुकं च दधतम् मुकुन्दविशिखं नमदवन्द्यफलदं निगमबृन्दतुरगं निरुपमम् सचण्डिकममुं झटिति संहृतपुरं परचिदम्बरनटं हृदि भज अनङ्गपरिपन्थिनमजं क्षितिधुरन्धरमलं करुणयन्तमखिलम् ज्वलन्तमनलं दधतमन्तकरिपुं सततमिन्द्रसुरवन्दितपदम् उदञ्चदरविन्दुकुलबन्धुशतबिम्बरुचिसंहति सुगन्धिवपुषम् पतञ्जलिनुतं प्रणवपञ्जरशुकं परचिदम्बरनटं हृदि भज
इतिस्तव ममुं भुजगपुङ्गवकृतं प्रतिदिनं पठति यः कृतमुखः सदः प्रभुपदद्वितयदर्शनपदं सुललितं चरणशृङ्गरहितं सरः प्रभव सम्भव हरित्पति हरिप्रमुख दिव्यनुत शङ्करपदम् स गच्छति परं न तु जनुर्जलनिधिं परमदुःखजनकं दुरितदम्।